सर्वेभ्य राम राम राम। सर्वे समागताः इति मन्ये। आम् आरब्धुं शक्यते। शक्यते वा? आमां सर्वेभ्यः। वाचामलं शरीरस्थवेद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धोता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्यजम्। अस्तु, गतदिने काशिकावृत्तेः पाठः प्रारब्धः। तत्र काशिकावृत्तेः पूर्वं याः वृत्तयः आसन् तेषां विषये किञ्चित् उच्यमानः आसम् अहं, तदेव अनुसरामि। क्षम्यताम्। तत्र वामनः जयादित्यः आदिमः, वामनश्च अपरः इति कृत्वा द्वौ आचार्यौ अस्य ग्रन्थस्य कर्तृत्वेन इतिहासकारैः निश्चीयते। अत्र जयादित्यस्तावत् अध्यायपञ्चकस्य कर्ता, वामनस्तावत् अवशिष्ट अध्यायत्रयाणां कर्ता इति श्रुतिः। मध्ये मध्ये कश्चन उल्लेखः वर्तते यत्र चतुर्थाध्याये चतुर्थे अध्याये अपि वामनस्य पङ्क्तयः सन्ति इति केषाञ्चन अभिप्रायः। षष्ठे सप्तमे च जयादित्यस्य सन्ति इति, एवं तत्र समावेशेन ज्ञायते यत् इयं काशिकावृत्तिः उभयोः नाम उभाभ्यामपि सम्पूर्णा रचिता आसीत् इति। एकावृत्तिः सम्पूर्ण समग्र अष्टकस्य जयादित्येन रचितम्, एका सम्पूर्णावृत्तिः वामनेनापि रचितमासीत् इति विरचितमासीत् इति ज्ञायते। मध्ये सम्भवतः येन केन कारणेनापि तत्र लोपः लुप्तिः अस्य ग्रन्थस्य जातः, तत्र भागशः तस्य उपलब्धिर्भवति। तस्य भागेन उपलब्धस्य ग्रन्थस्य समावेशः काशिकायां काशिकानगर्यां तावत् कृता इति, काशीनगर्यां कृतम् इति अस्य ग्रन्थस्य काशिका इति नामकरणं जातम्। अस्याः पूर्वम् अस्याः एव ग्रन्थस्य एकावृत्तिः इति एकावृत्तिः इति अपरा नाम आसीत्। एकावृत्तिः इति कुतः इत्यस्य अवगमनार्थं काशिकायाः तावत् पूर्वं पूर्वतिनी पूर्व प्राचीनायाः वृत्तयः आसन् अष्टाध्यायीसूत्राणां काशिकावृत्तिसदृशं अन्याः वृत्तयः आसन्, तेषामपि परिचयः तासामपि परिचयः करणीयः भवति। तत्र आचार्याः बहवः आसन्, पाणिनेनारभ्य काशिकावृत्तिपर्यन्तं, ततः अग्रेपि केचन आचार्याः सन्ति, तेषां सर्वेषामपि परिचयः कश्चित् करणीयः अस्ति। तस्य विषये किञ्चित् वक्तुमिच्छामि। अत्र पाणिना सूत्राणि रचितानि, पाणिना वृद्धिरादिचित्यारभ्य इति सूत्रपर्यन्तं पाणिनिना सूत्राणि रचितानि। तेषां रचनानन्तरं स्वयं तेनैव तस्य प्रवचनमपि कृतं, वृद्धिरादिचित् शब्द इति सूत्रस्य प्रवचनं व्याख्यानम् अपि शिष्येभ्यः पाणिनिना स्वयं कृतमासीत्। प्रवचनः तत् प्रवचनं प्रायेण तदा एव लुप्तं वा अथवा गच्छता कालेन लुप्तम् अस्ति। इदानीं तत् प्रवचनं पाणिनीयाचार्यस्य न लभ्यते, परन्तु तेषां शिष्याः ये सन्ति व्याडिप्रभृतयः, शोभूतिः व्याडि इति, तेषां वचनेन ज्ञायते यत् पाणिनिना स्वयं
स्वीयसूत्राणां रचितानां सूत्राणां विषये काचित् वृत्तिः अथवा उपन्यासक्रमः कश्चित् कृतः इति तद्विषये किञ्चित् वदामि एकनिमिषम्. तत्र श्वोभूतिः इति एकः आचार्यः पाणिनेरनन्तरं श्वोभूतिः अथवा पाणिनेः एव तावत् वक्तव्यं इज्ञणसम्प्रसारणमिति सूत्रं वर्तते. इज्ञणसम्प्रसारणमिति सूत्रे भाष्ये वर्तते वाक्यं तस्य व्याख्याने तत्र महाभाष्यमधिकृत्य भर्तृहरिणा व्याख्यानं कृतं महाभाष्यदीपिका इति. तद्व्याख्याने अपि पाणिनिना तावत् व्याख्यानं कृतमासीत् इति लभ्यते निदर्शनं. एकं निमिषं वदामि. तत्र उभयता हि आचार्येण शिष्याः प्रतिपादिताः केचित् वाक्यस्य केचित् वर्णस्य इति. तत्र विषयः कः इति चेत् इज्ञणसम्प्रसारणम् इति सूत्रम् इदस्ति. तत्र यणः स्थाने ये इग्वर्णाः आदिष्टाः भवन्ति तेषां सम्प्रसारणम् इति संज्ञा करणीया इति सूत्रस्य अर्थः भवति. एतस्य वाक्यस्यापि सम्प्रसारणम् इति संज्ञा करणीया इति पक्षद्वयं तत्र भाष्ये उपन्यस्तं वर्तते. तत्सर्वं कथम् इति चेत् तत्र उभयता हि आचार्येण शिष्याः प्रतिपादिताः केचित् वाक्यस्य केचित् वर्णस्य इत्युक्तं भवति. तत्र भर्तृहरिणा स्वीये महाभाष्यदीपिकायां विज्ञानसम्प्रसारणम् इति सूत्रस्य व्याख्यानावसरे एतत् सर्वम् उल्लिखितं. तेन किं ज्ञायते इति चेत् अत्र पाणिनिना स्वयम् एतस्य व्याख्यानं कृतमासीत् इति. अन्यः अपि एकः उल्लेखः भवति यत्र प्राक्कडारादेका संज्ञा इति सूत्रे. तत्र भाष्यं किमस्ति, कथं त्वेतत् सूत्रं पठितव्यं, किम् आकडारादेका संज्ञा, आहोस्वित् प्राकडारात् परं कार्यम् इति. कुतः पुनरियं सन्देहः, पुनरयं सन्देहः इति चेत् उभयता हि आचार्येण शिष्याः सूत्रं प्रतिपादिताः केचित् आकडारादेका संज्ञा इति, केचित् प्राकडारात् परं कार्यम् इति कृत्वा. एतद् उभयं निदर्शनम्. अन्यत् काशिकावृत्तौ अपि स्त्रीभ्यो द्विचः स्त्रीभ्यो ढक् इति सूत्रे शुङ्गा इति शब्दं, शुङ्गशब्दं स्त्रीलिङ्गम् अन्यं पठन्ति ततो ढकम् उदाहरन्ति प्रत्युदाहरन्ति शौङ्गेयः इति. द्वयमपि च एतत् प्रमाणम् उभयता सूत्रस्य सूत्रप्रणयनात् इति काशिकावृत्तौ अपि तत्र उल्लेखः आचार्यस्य दृश्यते. प्राकृताच्छा इति सूत्रे अपि जयादित्यः एवमेव वदति, सूत्रार्थद्वयमपि च एतत् आचार्येण शिष्याः प्रतिपादिताः तदुभयं प्रमाणम् इति. एतत् सर्वं तत्र निदर्शनं भवति. किमिति इति चेत् सूत्रकारस्य सूत्रप्रणयनानन्तरं तेनैव व्याख्यानमपि कृतम् इति. एतानि वचनानि तस्य सूत्रकारस्य सूत्रकारेण व्याख्यानमपि कृतम् इत्यत्र प्रमाणं भवति. भाष्यकारैः अपि एकम् उदाहरणं प्रस्तोष्यन्ते. तत्र मीनाति मीनोति दीङ्गां लिपि च इति सूत्रे मीनाति मीनोति दीङ्गां लिपि च इत्यत्र एज् ग्रहणम् अनुवर्तयति इति वाक्यं वदति भाष्यकारः. अनुवर्तयति इत्यत्र णिजन्तस्य कर्ता कः इति. अनुवर्तते इति वक्तव्यम्, अनुवर्तयति इति वाक्यं तत्र भाष्यकारेण उक्तम्. अनुवर्तयतेः णिजन्तस्य कर्ता कः इति चेत् पाणिनिरेव. तत्र पाणिना उक्तं स्यात् खलु, यदि एतावत्पर्यन्तं सूत्रस्य अनुवृत्तिर्भवति न भवति इति विषये पाणिनिना वक्तव्यमासीत्. तत्सर्वम् उक्तं कुत्र इति चेत् स्वीये व्याख्याने उक्तं. तद् इदानीं
नोपलभ्यते। एवञ्च पाणिनिना अपि व्याख्यानं कृतं, पाणिनिना स्वयं अष्टाध्यायी सूत्राणां व्याख्यानं कृतम् इति प्रथमः आचार्यः कः इति चेत्, प्रथमः वृत्तिकारः कः इति चेत् पाणिनिः साक्षात् अत्र क्षम्यताम् दृश्यते वा? इदानीं दृश्यते, इदानीं दृश्यते वा? कश्चन क्लेशः जातः अस्मिन्। प्राकडारादेका संज्ञा इति सूत्रे भाष्यं वर्तते, यत्र आचार्यः भाष्यकारः उभयथा हि आचार्येण शिष्याः सूत्रं प्रतिपादिताः, केचित् आकडारादेका संज्ञा इति, केचित् प्राकडारात् परं कार्यम् इति। एतत् उभयम् आचार्येण एव प्रतिपादितं वर्तते। एवं च कृत्वा तत्र व्याख्यानम् आचार्येण कृतम् इति ज्ञायते, केवलं सूत्ररचनं तदनन्तरं न किमपि कृतम् आचार्येण इति न। पाणिनिना सूत्रं सूत्राणि रचितानि, तदनन्तरं तस्य व्याख्यानमपि कृतम्। अस्य सूत्रस्य को अर्थः, तस्य किम् उदाहरणम्, अस्य कथं सञ्चारः इत्यादिकं सर्वं तत्र पाणिनिना स्वयं कृतम्। अतः प्रथमोचार्यः तावत् पाणिनिः। काशिकावृतौ अपि स्त्रीभ्यो ढक् द्विचः इति सूत्रस्य उल्लेखः काशिकावृतौ भवति। शुङ्गाशब्दं स्त्रीलिङ्गम् अन्ये पठन्ति, ततो ढकं प्रत्युदाहरन्ति शौङ्गेयः इति। द्वयमपि च एतत् प्रमाणम् उभयथा सूत्रप्रणयनात्, सूत्रस्य व्याख्यानात् इत्यर्थः। एवं भर्तृहरिणापि उक्तं, कुत्र महाभाष्यदीपिकायां यज्ञसम्प्रसारणम् इति सूत्रव्याख्यानावसरे, उभयथा हि आचार्येण शिष्याः प्रतिपादिताः, केचिद् वाक्यस्य केचिद् वर्णस्य इति। तत्र यज्ञः सम्प्रसारणमिति वाक्यस्यापि सम्प्रसारणसंज्ञा अपेक्षिता भवति। एवमेव ये यग्वर्णाः भवन्ति, यणः यण् स्थानिकाः ये यग्वर्णाः, तेषामपि सम्प्रसारणसंज्ञा वक्तव्या अस्ति। तदुभयं भाष्यकारेण सूत्रकारेणैव स्वशिष्याः पाठिताः, अतः तदुभयम् अपि प्रमाणं, तदुभयमपि अस्ति इति भर्तृहरिणा अङ्गीक्रियते। प्राकृताच्छा इति सूत्रे जयादित्यः काशिकाकारः, सूत्रार्थद्वयमपि च एतत् आचार्येण शिष्याः प्रतिपादिताः, तदुभयं प्रमाणम् इति वाक्यं वदति। एवञ्च तत्र एतावता नाम एतत् अवगन्तव्यं किमिति इति चेत्, जयादित्यकार नाम काशिकारचनकाला काले अपि सूत्रकारस्य काचित् वृत्तिः आसीदिति। तदनन्तरं वा अथवा भागशः आसीदिति वा अथवा सम्पूर्णमासीदिति वा इति न ज्ञायते, परं तावत्पर्यन्तं जयादित्यस्य कालपर्यन्तं काशिकावृत्तेः रचनावसरपर्यन्तं तावत् भाष्यकारस्य काचित् वृत्तिः आसीदिति अवगन्तुं शक्यते। भाष्यकारैरपि उच्यते, कुत्र मीनातिमीन् एकः सन्देहः, यथा भाष्यकाराः एकैकं वार्तिकं स्वीकृत्य व्याख्यानं करोति, किन्तु यदि सूत्रकारस्यैव वृत्तिः उपलब्धा तर्हि किमर्थं तस्य उपरि न किञ्चित् चर्चा कृता इति भासते। सत्यं भासते किल, यदि साक्षात् पाणिनिना किमप्युक्तं तर्हि भागशः तत्र लोपः स्यात् तदा। दयादित्यकाले कृत्स्ना आसीद् वा सम्पूर्ण समग्र आसीद् वा पाणिनेः, अथवा भागशः इतस्ततः कानिचन वाक्यानि उपलब्धानि वा इति लुप्तं स्यात्। स्यात् इद अद्यत्वे तु तादृशं वाक्यमपि नास्ति खलु, भागशोकं इदानीं तु सम्पूर्णं लुप्तम् अस्ति। भाष्यकारेरपि उच्यते, मीनाति मीनोति दीङ्गां लपि च इत्यत्र अनुवर्तयति भाष्यकार नाम एज् ग्रहणम् अनुवर्तयति इति वदति सः, एज् ग्रहणम् अनुवर्तते इति बहुत्र वर्तते, नाम यत्र यत्र अनुवृत्तिर्भवति वर्तते, एज् ग्रहणम् अनुवर्तते इति वदति भाष्यकारः। अत्र तावत् एज् ग्रहणम् अनुवर्तयति इति अनुवर्तिष्यामः इत्यपि वर्तते भाष्ये, यदि भाष्यं पठामश्चेत् तत्र अनुवर्तिष्यामः अनुवर्तते इत्येवमेव वदति, अनुवर्तयति इति नोच्चारयति भाष्यकारः। यदि तत्र अनुवर्तयति इति ण्यन्तप्रयोगः भवति चेत् तर्हि अस्य णिजन्तस्य
काचित् भवेत् कश्चित् भवेत् तत्र पाणिनिना किमपि काचित् वृत्तिः विरचिता आसीत् सालु इदानीं लुप्ता इति अवगन्तुं शक्यते तस्य यदि उपन्यासः कृतश्चेत् तेषां शिष्याः अपि स्युः खलु शिष्यानेव खलु बोधयति सूत्रकारः तर्हि प्रथमशिष्यः तावत् शोभूतिः इति शोभूतिः इति एकः आचार्यः सः पाणिनेः साक्षात् शिष्यः इति इतिहासकाराणाम् इतिहासज्ञानाम् अभिप्रायः वर्तते सूत्रन्यासकारः जिनेन्द्रबुद्धिः शुकः कृति इति सूत्रस्य वृत्तौ वदति सः तत्र इदं ग्लाजिस्थश्चक्स्नुः इति सूत्रं वर्तते ग्लाजिस्थश्चक्स्नुः इति सूत्रं वर्तते तत्र क्स्नुः इति केचित् पठन्ति सूत्रे यदि अष्टाध्यायीसूत्रं यदि चेत् पठन्ति तर्हि तत्र क्स्नुः इत्येव वर्तते तत्र गकारस्य प्रश्लेषः नास्ति ग्लाजिस्थश्चक्स्नुः तत्र गकारस्य अस्ति प्रश्लेषः गकारः परन्तु श्रुकः किति इत्यत्र नास्ति गकारः यदि मितिचा इति सूत्रमिति चेत् पश्यन्ति तत्र किमस्ति सूत्रस्य अर्थः को अर्थः तस्य मितिचा इति सूत्रस्य किति गिति गिति च परे अथवा निमित्तके ये गुणवृद्धिः प्राप्नुतः तेन भवतः इक्स्थानिकः ये गुणवृद्धिः प्राप्नुतः ते इक्स्थानिकौ ये गुणवृद्धिः प्राप्नुतः तेन भवतः इति नितिच इति सूत्रस्य अर्थः तत्र कितिङिति इति एतदुभयमेव पठ्यते यदि गिन्निमित्तकोऽपि गिन्निमित्तके गुणवृद्धिः अपि तत्र अनिष्टा एव गित् इति कश्चन वर्तते गित् गकारः इति यस्य गित् गकारस्य अपि तत्र उल्लेखः अस्ति इति कित् गित् ङित् इति एतत् तृतीयं तत्र वर्तते ङितिच इति सूत्रे तत्र गित् इत्यस्य किम् उदाहरणम् इति चेत् ग्लाजिस्थश्च घ्स्नुः इति सूत्रम् उदाहरन्ति घ्स्नुः गिति परे गित् प्रत्ययः सः घ्स्नुः इति भूष्णुः इत्यादि तस्य उदाहरणानि तत्र श्रुकः किति इति सूत्रे अपि तत्र गकारं प्रश्लेषयन्ति गकारस्य प्रश्लेषः नास्ति इति तत्र नाम इड्विषयकः सूत्रः इड्निषेधकसूत्रमिति मन्ये इड्निषेधकं सूत्रं श्रुकः किति इति तत्र गकारस्य प्रश्लेषः अस्ति वा नास्ति वा इति मध्ये चर्चः तत्र केचित् पठन्ति केचित् न पठन्ति इति तत्र चर्चा कृता तद्विषयकमत्र केचिदत्र द्विककारकनिर्देशेन गकारप्रश्लेषं वर्णयन्ति इति पङ्क्तिं विवृण्वन् केचित् शोभोतिव्याडिप्रभृतयः श्रुकः किति इत्यत्र द्विककारकनिर्देशेन हेतुना चर्तुभूतो गकारः प्रश्लिष्टः इत्येवम् आचक्षते एवं च तत्र श्रुकः किति इति सूत्रे गकारः अस्ति इति केषाञ्चन अभिप्रायः विदुषाम् अन्येषां तावत् गकारः नास्ति केवलः ककारः इति तत्र के एवं पठन्ति इति चेत् व्याडिप्रभृतयः शोभूतिव्याडिप्रभृतयः ककारं प्रश्लेषयन्ति इति अतः यदि ते प्रश्लेषयन्ति तर्हि तत्र तैरपि काचित् वृत्तिः विरचिता स्यात् अतः ते शोभूतिः एकः आचार्यः शोभूतिराचार्यः एकां वृत्तिं रचितवान् सूत्रस्य उपरि सूत्राणाम् उपरि महाभाष्येऽपि स्थानिवत्सूत्रे एतत् शोभूतेः उल्लेखः वर्तते यत्र स्तोष्याम्यहं पादकमोद ओदवाहिं ततः श्रूतिं पतनीं च तत्र शोभे इति शब्दस्य उल्लेखः वर्तते भाष्येऽपि एवं च किं ज्ञायते महाभाष्यस्य रचनात् पूर्वमेव शोभूतिना एका वृत्तिः रचिता आसीत् इति एवं तदनन्तरं व्याडिः इति अपरः आचार्यः एषो अपि पाणिनेः शिष्यः साक्षात् शिष्यः इति तस्य अपरः नाम वर्तते अपरं नाम किं दाक्षायणः इति दाक्षायणः इति अपरं नाम तस्य इतोपि तस्य अन्यानि नामानि सन्ति तस्य शोभोतेरेव व्याडिरपि पाणिनेः साक्षात् शिष्यः इति विदुषां मतं विन्ध्यस्थः दाक्षायणः मेधावी नन्दिनीसुतः इति व्याडेः अभिधेयः
इति तस्यैव व्याडेः अपराणि नामानि सन्ति इति तत्र गण तेनैव अनेनैव व्याडिना संग्रहः इति कश्चन ग्रन्थः विरचितः तत्र गणपाठे संग्रह इति शब्दः पठ्यते तत्र व्याडिना संग्रह नामकः ग्रन्थः रचितः इति तमधिकृत्य संग्रह संग्रहो नामकौ ग्रन्थः भाष्यकारे संग्रहे इति उक्तम् इति भाष्यकारः वदति पश्पशायां तत्र संग्रहे एतदुक्तम् इति तत्र तस्य रचनकारः कः संग्रहस्य रचनकारः कः इति चेत् व्याडिः इति इतिहासज्ञः न्यासकारः जिनेन्द्रबुद्धिः अपि श्युकः कृते इति सूत्रे यथा पूर्वमुक्तं व्याडिः शोभूतिप्रभृतयः तत्र गकारप्रश्लेषं कुर्वन्ति इति व्याडिः इति एकः आचार्यः तेनापि काशिकावृत्तिसदृशं सदृशी वृत्तिः एका सदृशा एका वृत्तिः तेनापि रचिता इति कुणिः इति आचार्यः तस्य कालः न ज्ञायते भर्तृहरिकैयटहरदत्तादयः आचार्यं कुणिम् उल्लिखन्ति एते आचार्याः कुणिम् उल्लिखन्ति अतः कुत्र एङ् प्राचां देशे एङ् प्राचां देशे इत्यत्र येषां व्यावृत्त्यर्थं कुणिनापि तद्धितग्रहणं कर्तव्यम् अतो गणपाठाः एव ज्यायान् अस्यापि वृत्तिकारस्य इत्येतद् एतेन प्रतिपादयति इति कः एते सर्वे नाम भर्तृहरिः वदति भर्तृहरिः स्वीये भाष्यदीपिकायाम् एवं वदति येषां व्यावृत्त्यर्थं कुणिनापि तद्धितग्रहणं कर्तव्यं नाम तद्धितग्रहणम् अपेक्षितं वा न वा इति तत्र एङ् प्राचां देशे इत्यत्र काचित् चर्चा कृता वर्तते तद्विषये कुणेः आचार्यस्यापि तत्र मतसूचनम् अथवा तस्य अभिप्रायस्य काचित् चर्चा कृता तत्र कुणिराचार्यः किं वदति तस्य को अभिप्रायः इति चर्चाकरणेन तत्र किं ज्ञायते आचार्येण कुणिनापि काचित् वृत्तिः लिखिता स्यात् इति कुणिना प्राग्रहणम् आचार्यनिर्देशार्थं व्यवस्थितविभाषार्थञ्च व्याख्यातम् इति कयटे वर्तते प्राग्रहणम् एङ् प्राचां देशे इत्यत्र प्राक् ग्रहणम् इदस्ति तत्र कैयटः अपि तत्र व्याख्यानसन्दर्भे तत्र व्यवस्थितविभाषार्थम् इति वदति कैयटः सो किं ज्ञायते इति चेत् तत्र एका वृत्तिः कुणिनापि कृता व्याख्यानम् इति माधुरीवृत्तिः इति अपरः अस्य कर्ता कः इति एतावता न निश्चितः अस्य कः कर्ता यथा काशिका इति देशस्य नाम एवमेव मथुरायां प्रवृत्तम् इति माधुरीवृत्तिः तस्य एकमेव उदाहरणं पुरुषदेवस्य भाषावृत्ते भाषावृत्तिग्रन्थे लभ्यते माधुर्यां तु वृत्तौ अशिष्यग्रहणम् आपादमनुवर्तयति अनुवर्तते इति तत्र तदशिष्यं संज्ञाप्रमाणत्वात् इति सूत्रं वर्तते कुत्र प्रथमाध्यायस्य द्वितीये पादे तदशिष्यं संज्ञाप्रमाणत्वात् इति अशिष्यम् एतत् सर्वम् अशिष्यम् एतत् नापेक्षितम् इति कृत्वा अशिष्यं वदति सः सूत्रकारः अशिष्यप्रकरणम् एकं प्रस्तौति तत्र अशिष्यम् इति पदं कियत्पर्यन्तं गच्छति पादस्य समाप्तिपर्यन्तं गच्छति इति माधुरीवृत्तौ उक्तं वर्तते तेषाम् अभिप्रायः एतत् सर्वं तावत् माधुरीवृत्तिः इतः पूर्वं वा एतावत्पर्यन्तं माधुरीवृत्तिः कदा विरचिता इति चेत् भाष्यकारस्य अनन्तरं भाष्यकारस्य अनन्तरकालिका एषा वृत्तिः माधुरीवृत्तिः एतत् पूर्वं यदासीत् व्याडिः कुणिः अथवा शोभूतिः एते त्रयः तावत् भाष्यकारस्य पूर्ववर्तिनः एषः तावत् माधुरीवृत्तिः तावत् अपरकालिका वृत्तिः तत्र महाभाष्ये तावत् प्रकारान्तरेण तत्र कः अशिष्यप्रकरणं यदस्ति तत्सर्वं नापेक्षितं तदनन्तरम् एकशेषप्रकरणं तत्सर्वं नापेक्षितम् इति प्रकारान्तरेण तत् खण्डयति भाष्यकारः तमनुसृत्य माधुरीवृत्तिरपि तथैव व्याख्यानं करोति
सर्वं तत्र वर्तते। वररुचिः, वररुचिः इति एकः आचार्यः, सः विक्रमादित्यस्य समकालिकः, विक्रमादित्यस्य सभायाम् एषः आसीत् इति तत्र सूचना लभ्यते। तत्र अयं वररुचिः वार्तिककारः यः अस्ति वररुचिः तस्मात् भिन्नः, अयं वररुचिः भिन्नः, वार्तिककारः वररुचिः भिन्नः एव। असौ अनेकेषु विषयेषु ग्रन्थान् व्याकरणेतरानपि रचितवान् सः, विक्रमादित्यस्य सभ्यः आसीत् सभायाम्, अस्यापि कालिदासस्य ज्योतिर्विदाभरणम् इति एकः ग्रन्थः अस्ति कालिदासस्य, तस्य तस्मिन् अयं श्लोकः लभ्यते, धन्वन्तरिः क्षपणकः, एवं तत्र अन्ते वररुचिर्नव विक्रमस्य इति, विक्रमादित्यस्य एते नव सभ्याः आसन् इति तत्र वररुचेः उल्लेखः क्रियते। कालिदास समकालिकः, विक्रमादित्यस्य समकालिकः अयमाचार्यः, एषः भाष्यकारस्य अनन्तरम् एतेन सूत्राण्यधिकृत्य काचिद्वृत्तिः लिखिता अस्ति। तदनन्तरं जैन्द्रव्याकरणकारः देवनन्दी इति, एषः जैनमतीयः आचार्यः, एते पूज्यपादाः इति अपि अस्य अभिधेयं श्रूयते। जैनेन्द्रव्याकरणम् इति एतेन व्याकरणमपि रचितं, स्वीयं व्याकरणं, तेनैव सह एतेषां सूत्राणामपि, पाणिनीयसूत्राणामपि काचित् वृत्तिः लिखिता आसीत्, परम् इदानीं नष्टा। तस्य शब्दावतरणन्यासः इति एका टीका तेन रचिता आसीत्, तदिदानीं इदानीं नास्ति, सा लुप्ता एव अस्ति इति। दुर्विनीतः इति कश्चन अपरः आचार्यः, तस्य शब्दावताराख्या पाणिनीयटीका अनेन विरचिता इति श्रूयते। तत्र कश्चन उल्लेखोऽपि वर्तते, श्रीमत्कोङ्कणमहाराजाधिराजस्य अवनीतनाम्नः पुत्रेण शब्दावतारकारेण देवभारतीनिबद्ध बृहत्कथेन किरातार्जुनीय पञ्चदश सर्गटीकाकारेण दुर्विनीतनामधेयेन इत्यादि। हिन्दीभाषायां वदामि वा किञ्चित्? भवतु वा, भवतु वा, चिन्ता नीरसः जायमानः अस्ति अतः न न चिन्ता। अब हम इस पूरे इतिहास को अगर हम देखेंगे, जैसे पाणिनी से लेकर अब तक जितने भी वृत्तियां हम देखते हैं, उसमें अपने अपने मतानुसार लोगों ने उनका जो अभिप्राय है उसको भी उसमें सम्मिलित किया हुआ है। जैसे जैनेन्द्र व्याकरण है, जैसे हम कल भी हमने एक ग्रंथ का नाम लिया था हरिनामामृत व्याकरण, तो व्याकरण का जो सार है, वो जो नियम है, वो तो है उसमें, परंतु उसके साथ साथ क्या है, उनकी जो अपनी धारणा है उसको भी उन्होंने उसमें सम्मिलित किया है। जैसे हरिनामामृत व्याकरण एक व्याकरण है जिसमें उन्होंने अपने जो सिद्धांत है भक्ति का और नाम स्मरण का, उसको उसमें शामिल करके, परंतु रचना का जो ढांचा है, स्ट्रक्चर जो है, वो तो पाणिनि के समान ही रखा है। उसका जो सूत्रों का रचन करने का जो स्वरूप है, या उसका जो नियमावली है, उसको तो उन्होंने वैसे ही रखा है, परंतु अपने तरफ से थोड़ा सा उन्होंने व्याख्यान में साथ साथ जोड़ा है। तो ये सारी बात जो है उनके अपने अपने व्याकरणों में दिखता है। जैसे इन्होंने जैनेन्द्र व्याकरण में आप देखेंगे तो उनके अपने अभिप्राय को उस रूप में व्याकरण में लिखा है। तो उसके साथ साथ उन्होंने क्या किया है, उसको पूरे व्याकरण को उपेक्षा नहीं की उन्होंने, जो पाणिनि के जो शास्त्र है उसको उपेक्षित ना करके उसकी भी एक व्याख्यान लिखा हुआ है उन्होंने। तो ऐसे बहुत से आचार्य ऐसे हुए हैं जो अपने अपने मतों के अनुसार, अपने अपने विचारधारा के अनुसार उन्होंने अपने अपने व्याकरण जो है उन्होंने खुद रची है, परंतु सबके आधार जो है वो पाणिनि के जो शब्दानुशासन है, तो उसी के आधार पे उन्होंने सारे बात जो है वो बताते गए हैं। और चुल्ली भट्ट और निर्लूर नाम के दो आचार्य हुए हैं जिन्होंने काशिका वृत्ति के जो प्रारंभिक श्लोक है, वृत्तौ भाष्ये तथा नाम नाम था
नाम धातु पारायणादिशु, ऐसे जो पहला एक श्लोक जो आता है उसमें जो वृत्तव शब्द का व्याख्यान करते समय हरदत्त और न्यासकार दोनों ने जो है वृत्तव शब्द का व्याख्यान करते हुए चुल्ली भट्ट और निर्लूर नाम के दो आचार्यों का स्मरण किया है, तो उन्होंने भी एक वृत्ति लिखी थी सूत्र के विषय पे। पाणिनि के जो सूत्र हैं उनके उनको विवरण करते समय इन दो आचार्यों का उल्लेख उन्होंने किया है, तो इससे भी पता लगता है कि काशिका वृत्ति के बनने से पूर्व भी कुछ ऐसे आचार्य थे जिन्होंने सूत्रों के व्याख्यान की थी। तो उन सब का जो निदर्शन है, इसका इतिहास का क्या आवश्यक है यहाँ पर आप देखें, तो अब जो हम काशिका वृत्ति को हम पढ़ेंगे तो उनमें इन सारे आचार्यों के जितने काशिकाकार के काशिका के रचन काल में जिन सूत्रों का या जिन आचार्यों का जो विचार सरणी थी उन सब का जो है सार जो है आपको काशिका में देखने को मिलेगा। ये जो है ये अर्वाचीन जो ग्रंथ है जो आज हम पढ़ रहे हैं कौमुदी इत्यादि, तो इन ग्रंथों में वो दुर्लभ है। तो पूर्वाचार्यों की क्या राय थी इस विषय पे, उनका क्या अभिप्राय था, तो इस सूत्र में उनका प्राचीन आचार्यों का क्या अभिप्राय हुआ हो सकता था, तो ये सारी बात जो है आज जो हम पठन क्रम में हम देखते हैं कौमुदी इत्यादियों में ग्रंथों में तो वो दुर्लभ है, जिसके लिए काशिका जो है तो एक स्थान है जहाँ पर पूर्वाचार्यों का जो मत अभिप्राय है उन सबको उन्होंने उल्लेखित किया है। तो ये सारी बात जो है चुल्ली भट्ट और निर्लूर आदि उन सबके जो अभिप्राय है उसको आप काशिका में पाएंगे। एक और आचार्य उन दोनों के बाद हुए थे चूर्णी नाम के आचार्य, जिन्होंने न्यास वृत्ति जो लिखे उन्होंने, तो उनके जो श्रीचंद्र भट्टाचार्य श्रीपति दत्त विरचितात् कातंत्र परिशिष्टात् तथा जगदीश भट्टाचार्य कृतात् शब्दशक्ति प्रकाशकातः चूर्णेराचार्यस्य उदाहरणं द्वयम् उदाहरणं। तो चूर्णी आचार्य के जो दो उदाहरण है उसको वहां पर ये तो जो दो आचार्य हैं वो ये उल्लेखित करते हैं, तो इससे पता लगता है कि चूर्णी नाम के भी एक आचार्य हुए थे जिनका शब्द शास्त्र के ऊपर एक व्याख्यान हुआ करता था। जैसे आप उनका विषय कहा है उन्होंने उदाहरण उस प्रसंग में लिखा है, जैसे दो व्यंजनों को आप एक साथ उच्चारित करेंगे जैसे संयोग जो होता है, तो उसमें दो व्यंजन या दो से ज्यादा व्यंजनों का यदि आप संयोग करेंगे तो उसमें उसका उच्चारण क्या होगा, या सजाती या विजाती उसमें क्या होगा, तो इसकी जो चर्चा है वो आपको भाष्य में भी मिलेगा। जैसे आप एकस्य वा अनेकस्य वा उच्चारणे नास्ति विशेषा इति कृत्वा तत्र भाष्ये अपि चर्चा कृता अस्ति, उसी के आधार पर उनको ये जो चूर्णी नाम के आचार्य हैं उनका भी एक अपना अभिप्राय है, तो उसको उन्होंने अपने जो वृत्ति ग्रंथ था उसमें उनका उस अभिप्राय को भी उन्होंने उसमें शामिल किया हुआ था। तो ये सारी बात जो है आपको काशिका में भी देखने को मिली। तो इसके बाद ये सारे चूर्णी आचार्य के बाद आते हैं वामन और जयादित्य। वामनः जयादित्यः इति एतौ द्वौ अपि आचार्यौ काशिकावृत्तेः रचनाकारौ इति इतिहासज्ञः। तत्र वृत्तिकारः इति वृत्तकारस्य एकस्य उल्लेखः क्रियते, बहुत्र वृत्तिकारः एवमाह इति। तत्र वृत्तिकारः यदि एकः चेत् तर्हि वामनजयादित्यो कथम् एकः स्यात् खलु इति चेत्, यद्यपि अत्र वृत्तिकारो द्वौ परन्तु इतिहासे यदि पठामः इतिहासस्य पुटानि यदि पश्यामश्चेत् तत्र किं ज्ञायते इति चेत्, यदि एकस्य ग्रन्थस्य रचनाकारो द्वौ स्तः तर्हि अनयोर्मध्ये एकतरस्य उल्लेखः भवति प्रायेण, यथा निरुक्तशास्त्रस्य व्याख्यानसन्दर्भे द्वौ आचार्यौ दृश्येते, एकः स्कन्दः इति एकः महेश्वरः इति, परन्तु निरुक्तस्य व्याख्यानकर्ता कः इति चेत् तत्र स्कन्दस्य उल्लेखः भवति महेश्वरस्य उल्लेखः न भवति, प्रायेण तथा अस्ति। अतः अत्रापि काशिका वृत्तिकारः इति एकस्य उल्लेखः तत्र प्रायेण जयादित्यस्य उल्लेखः अधिकः भवति, वामनः तदनन्तरकाले उत्तरभागः यदस्ति काशिकावृत्तेः उत्तरभागः तस्य कर्ता वामनः, पूर्वार्धभागस्य कर्ता
जयादित्यः द्वित्राः इतोपि आगच्छेयुः इति मन्ये यायं काशिका वृत्तिः अस्ति सा अद्य उपलभ्यमानासु वृत्तिषु अत्यन्तं प्राचीनतमा वृत्तिः इतः पूर्वं याः आसन् अतः अद्य लुप्तप्रायाः नष्टप्रायाः अथवा भागशः विद्यते वा अथवा तदपि नास्ति वा इति वक्तुं न शक्यते परन्तु काशिका तावत् समग्रा इदानीं वर्तते उपलभ्यमानासु वृत्तिषु एषा तावत् एका अत्यन्तं प्राचीनतमा अतः अस्य काचित् वैशिष्ट्यम् अतः क्वचित् सूत्रेषु यदि यथा ह्यः अपि मया उक्तं कष्टाय क्रमणे इत्यादिषु सूत्रेषु किं निपात्यते इति भाष्यकारः अत्र निपातनस्य चर्चा एव नास्ति वृत्तौ एवं मतभेदः कुतः इति चेत् तत्र वृत्तिकारस्य अन्ये आचार्याः ये आसन् तेषाम् अभिप्रायं तत्र मम वृत्तिकारः स्वीये ग्रन्थे प्रस्तौति अतः भाष्यकारः भाष्यकारस्य विरुद्धम् अस्य वचनम् इति कृत्वा एवम् अस्य अनादरः नैव करणीयः ग्रन्थस्य अस्याः अत्यन्तप्राचीनतमा व्याख्याना इति चेत् पश्यामः अस्याः काशिकावृत्तेः यदि व्याख्यानरूपं ग्रन्थम् इति चेत् पश्यामस्तर्हि तर्हि न्यासकारः न्यासकारस्य ग्रन्थः एव काशिकाविवरणपञ्चिका इति तस्य नाम न्यासः इति यद् अद्य पश्यामः तत् न्यासः कः इति चेत् तस्य काशिकाविवरणपञ्चिका इति नाम आसीत् तस्य न्यासः इति अद्यत्वे तस्य व्यवहारः क्रियते एवं च एतौ वामनजयादित्यौ तत्र वामनजयादित्यौ इत्यत्र अल्पाच्स्तरमिति पूर्वप्रयोगः जयादित्यवामनः इति स्यात् आदिमः जयादित्यः अपरः वामनः तत्र अल्पाच्स्तरत्वात् तत्र वामनस्य पूर्वप्रयोगः क्रियते जयादित्यः वामनात् प्राचीनः अथवा पूर्वतनीनः अत्र अस्मिन् देशस्य अस्य देशस्य इतिहासकारः इतिहासम् उक्तवान् सः कः चीनीयदेशस्य यात्री इत्सिङ्गः तस्य लेखनानुसारेण इति चेत् पश्यामः तत्र सः वदति अष्टादशोत्तरे सप्तशततमे वर्षे संवत्सरे तस्य जयादित्यस्य मरणं मृत्युः इति सः उल्लिखति स्वीये भारतीय इतिहासग्रन्थे सो यदि 718 तस्मिन् संवत्सरे यदि तस्य मृत्युर्चेत् भवति तर्हि तस्मात् पूर्वं तस्य आयुः नाम सप्तशते तस्य कालः सप्तशतः सप्तशततमः तस्य कालः इति अवगन्तुं शक्यते तस्य काशिकायामपि भारवेः एकं सूत्रं नाम श्लोकं पद्यांशः वर्तते काशिकावृत्तौ तावत् तस्य भारवेः पद्यांशस्य उदाहरणं भवति तेन स्पष्टं किम् इति चेत् भारवेरपि भारवेः अस्य काशिकावृत्तेः अपि पूर्वमासीत् भारवेः तस्य रचना तस्य पद्यांशस्य उल्लेखः यदि काशिकावृत्तौ दृश्यते चेत् तर्हि काशिकावृत्तिः तदनन्तरं विरचिता इति अवगन्तुं शक्यते एवं तदनन्तरं वामनः वामनस्य कालः कः इति चेत् सोपि तदा एव समकालिकः सः जयादित्यस्य समकालीनः संस्कृते इतिहासस्य अवलोकनेन ज्ञायते किम् यत् वामनः इति एकः न अनेके वामनाः आसन् के एकः विश्रान्तविद्याधरः इति सम्यकस्य जैनग्रन्थस्य कर्ता आसीत् जैनव्याकरणग्रन्थस्य कर्ता एकः अस्ति द्वितीयः अलङ्कारिकः एकः तृतीयः कश्चित् लिङ्गानुशासनमधिकृत्य किमपि तेन कश्चन ग्रन्थः विरचितः एतेभ्यः अन्यः अयं वामनः तावत् एतेभ्यः जैनव्याकरणग्रन्थकार अन्यः
न अलङ्कारिकः न च लिङ्गानुशासनस्य कर्ता अयं वामनः अन्यः एव अस्ति भागवृत्तिकारेण तत्र तत्र काशिकायाः खण्डनं कृतं भागवृत्तिकारः एकः आसीत् भाषावृत्तिकारः इति पुरुषोत्तमदेवस्य भाषावृत्तिः इति कश्चन ग्रन्थः वर्तते तत्र उभयत्रापि काशिकायाः खण्डनं कृतं तत्र तत्र भागवृत्तेः कालः कश्चित् सुज्ञायते कुत्र कदा इति चेत् सप्तशत सप्तमशताब्दौ अस्य कालः इति 701 इति आरभ्य 705 पर्यन्तं तस्य कालः इति निष्कर्षः तदनुसारेण वामनस्यापि कालः तस्य प्राक् अथवा तस्य सप्तमशताब्दे तस्य शताब्दौ अस्य कालः इति वामनस्यापि कालः इति उपगन्तुं शक्यते एतेन किं जयादित्यः वामनः समकालिकौ एतौ इति अवगन्तुं शक्यते कालस्य इदानीं काशिकावृत्तिः या इदानीम् अस्ति यस्याः अध्ययनम् इतः परम् अस्माभिः क्रियते तस्य कियान् भागः वामनस्य कियान् भागः जयादित्यस्य इति विषये अनेके विद्वांसः मताभिप्रायं प्रस्तुवन्ति तत्र बहवः एतद् आमनन्ति किमिति चेत् अध्यायपञ्चकं यावत् जयादित्यस्य अवशिष्टो भागः वामनस्य इति हरि ओम् श्रूयते श्रूयते वा श्रूयते वा क्षम्यतां चिन्ता नास्ति यदि वयं पश्यामः काशिकावृत्तेः व्याख्यानानि पश्यामश्चेत् तत्र हरदत्तः पतमञ्जरीकारः न्यासकारः एतयोरुभयोरपि व्याख्यानस्य अवलोकनेन अवगम्यते चेत् एतैः वामनजयादित्यैः तावत् एताभ्यां वामनजयादित्याभ्यां सम्पूर्णा काचिद् वृत्तिः रचिता आसीत् तद् तेषां रचनात् पूर्वमपि हरदत्तस्य न्यासकारस्य रचनात् पूर्वमपि न्यासग्रन्थस्य रचनात् पूर्वमपि सा सुलभा आसीत् नाम लभ्यते स्म तदनं यदा अनन्तरे तस्य विलोपः लुप्तिः जाता परन्तु न्यासः इति योऽयं ग्रन्थः अद्य विद्यते सम्मिश्रितस्यैव अथवा न्यासस्यापि सम्मिश्रणं जातमिति नैव अवगन्तव्यं नाम जो हम काशिकावृत्ति आज जो हम देखते हैं उसमें भागशः जयादित्य का और भागशः उनका भाग जो है वामन आचार्य का है तो उसमें जो व्याख्यान है उसकी जो व्याख्यान है काशिकावृत्ति के जो व्याख्यान है न्यासकार और पदमंजरीकार उनके व्याख्यान से पता लगता है कि दोनों जो हैं उन्होंने पूर्ण अष्टाध्यायी के संपूर्ण सूत्रों के ऊपर व्याख्या लिखी थी एक वृत्ति लिखी थी परंतु जो उनके संदर्भ में भी था जैसे न्यासकार जी जो थे उनके अध्ययन काल में भी उनकी जो पूरी समग्र जो व्याख्या थी वो उपलब्ध थी परंतु उसके बाद जब वो ग्रंथ रचन करते हैं तब तक वो नष्ट हो चुकी थी पता नहीं बीच में कौन से आक्रांत आए थे जिन्होंने इसका नाश कर दिया था तो बीच काल में जब उनके न्यासकार ने अपने जो ग्रंथ का रचन किया था तो उस संदर्भ तक वो नष्ट हो चुके थे भागशः तो जो बचे हुए थे जिनका सम्मिश्रण करके तो न्यासकार ने उसकी व्याख्यान की है तो न्यासकार जो थे उनको ये विदित था कि ये पूरे वामन जो है उन्होंने पूरी एक वृत्ति लिखी है और जयादित्य के भी एक पूरी व्याख्या है एक वृत्ति ग्रंथ है परंतु जब वो ग्रंथ लिखते हैं स्वयं अपने न्यासकार अपने न्यास ग्रंथ त,
तब तक उसका जो है लुप्त हो चुका है। तो ये एक इतिहास का इतिहास में एक अन्वेषणीय एक विचार है जिसको आप देख सकते हैं। भाषावृत्तिकार और भागवृत्तिकार जो खंडन करते हैं, जो काशिका का खंडन करने वाले अनेक आचार्य हुए हैं, उसके बाद के जितने भी आचार्य हुए हैं उन्होंने बहुतों ने इसका काशिकावृत्ति का बहुत खंडन किया है। यहाँ भाष्यकार असंबद्ध लगते हैं, जो भाष्यकार के अनुसार वृत्तिकार जो है वो असंबद्ध लगते हैं, ऐसे ऐसे करके बहुत से खंडन भी हुआ है। तो उस खंडन जो करते हैं वो खंडन किस ग्रंथ का हुआ है, या जो पूर्ण वामन जी का जो पूर्ण ग्रंथ है उसका खंडन हुआ है, या वृत्ति जयादित्य का जो संपूर्ण ग्रंथ है उसका खंडन किया है, तो देखते हैं। तो ये जो सम्मिश्रण हुआ है उन दोनों का भागशः, तो उसी का खंडन हम देखते हैं। तो ग्रंथ रूप जब तक हुआ था तब तक इनका नष्ट हो चुका था, इनका जो संपूर्ण ग्रंथ जो था उसका नाश हो चुका था। जो बचा हुआ था उसका सम्मिश्रण करके उसको हम बाद के सारे वृत्तियों के लिए आधार रूप इसको माना है। तो ये जो है इसकी सूत्रकार का, ये जो वृत्तिकारों का एक इतिहास है। तो हम काशिका वृत्ति जो हम देखते हैं उसमें क्या क्या अंश है, क्या क्या नहीं है, आप इसको देखें तो इसमें तो इसका क्षम्यताम काचित मनीषा भगिनी प्रतीक्षते इति मन्ये एवं वा। दृश्यते वा तेपि समागताः इति मन्ये आगताः दृश्यते। तो जो जयादित्य और वामन आचार्य के दोनों आचार्यों के द्वारा जो रचित ग्रंथ है उनका क्या नाम था इसके बारे में भी जानकारी नहीं है। जो इन दोनों के सम्मिश्रित जो ग्रंथ है उसका सम्मिश्रण जो है वो काशी नगर में हुआ था, तो इस कारण काशिका ये जो नाम है तो इसके सम्मिश्रण होने का जो स्थान है उसको दर्शाता है। तो काश्याम ये तो सम्मिश्रितम इति कृत्वा काश्यादिभ्यष्टौ, इस सूत्र के अनुसार काशिका ये जो शब्द है ये निष्पन्न होता है। तो ये इस कारण जो है इसका काशिकावृत्ति काशी नाम के कोई आचार्य नहीं थे, इसके लिखने वाले दो अलग आचार्य थे, परंतु इनका जो सम्मिश्रण जो हुआ था वो काशी नगरी में हुआ था। तो इस कारण इसका काशिका ये नाम है। तो इसमें क्या है, इसका एक और नाम, यानी इस काशिका वृत्ति के एक और नाम प्रसिद्ध जो था उसका वो था एक वृत्ति नाम। ये एक नाम हुआ करता था काशिका वृत्ति के। काशिका वृत्ति को एक वृत्ति क्यों कहते थे, क्योंकि ये जो काशिका वृत्ति है तो इसमें वैदिक विषय और लौकिक विषय ऐसे विभाग नहीं है। इसमें जो सूत्र जहां उपन्यस्त है सूत्रकार के द्वारा, तो उस सूत्र के सारे विषयों को उसी स्थान पर व्याख्यान की है काशिका वृत्ति के संदर्भ में हम देखेंगे। दूसरे आचार्य जो भागवृत्तिकार हैं, भाषा वृत्तिकार हैं, उनके संदर्भ में आप देखेंगे तो उन्होंने इसको पृथक किया है। जैसे आप कौमुदी ग्रंथों में भी हम देखते हैं, जैसे वैदिक प्रकरण करके एक अलग ही प्रकरण कर दिया उन्होंने, तो ऐसे काशिका वृत्ति में आपको देखने को नहीं मिले। ये जो विभाग जो करते हैं वैदिक शब्दों का अलग विभाग, लौकिक शब्दों का अलग एक और विभाग, तो ये जो विभाग परिकल्पना है तो ये जो है आपको काशिका वृत्ति में देखने को नहीं मिलेगी। तो इस कारण वो एक वृत्ति है, अलग अलग वृत्ति नहीं है इसमें। तो ये जो भाग है ये दूसरे ग्रंथों में आपको देखने को, तो इस कारण काशिका वृत्ति का एक और नाम हुआ करता था एक वृत्ति, जो आज उतना प्रसिद्ध नहीं है। काशिका वृत्ति जितनी, ये जो नाम जितना प्रसिद्ध है उतना प्रसिद्ध जो है वो एक वृत्ति शब्द जो है वो उतना प्रसिद्ध नहीं है, परंतु इसका एक वृत्ति कर कहीं इतस्ततः उल्लेख आपको देखने को मिल सकता है। तो ये सारी बात जो थी वो काशिका की थी। तो इदानीं पुनः अध्ययन से किं प्रयोजनम्, काशिका वृत्ते अध्ययन से किं प्रयोजनम्, यथा मया पूर्वमपि उक्तम् ह्यः, अद्यत्वे बहूनां वृत्तीनां तत्र समावेशः अथवा उद्ग्रन्थानां सर्वेषां तावत् शब्दमनोरमः
प्रौढमनोरमा लघुशब्देन्दुशेखरः इत्यादीनां ग्रन्थानाम् अध्ययनं यदि कुर्मः तत्र आधारग्रन्थः कः इति चेत् कौमुदीग्रन्थ एव दीक्षितविरचितानां कौमुदीग्रन्थः एव आधारः एतस्य इदानीं स ग्रन्थः इदानीम् अस्ति इति कारणेन अन्येषां वृत्तिग्रन्थानाम् अध्ययनस्य किं प्रयोजनं भवति दूसरे ग्रन्थों के अध्ययन से क्या लाभ मिलेगा अगर हमें कौमुदी ग्रंथ से ही सारे इष्टार्थ सिद्ध हो रहे हो तो आपको दूसरे वृत्ति ग्रंथों के अध्ययन से क्या लाभ मिलने वाला है तो उस दृष्टि से आप काशिका वृत्ति को आप परिचालन करेंगे तो इसके अध्ययन से ये सारे प्रयोजन है एक एक पाणिनि के जो आचार्य के जो सूत्र रचन क्रम है सूत्र रचन क्रम यह पाणिनि आचार्य से वर्तते मनसि स क्रम ज्ञायते क्या आचार्य के मन में ये विचार है जिसके लिए सूत्र को इस रूप में रच रहे हैं तो ये जो बात है ये आपको काशिका वृत्ति के अध्ययन से मिलेगा जो दूसरे व्याख्यान ग्रंथों में जैसे दूसरे वृत्ति ग्रंथों में आपको ये देखने को नहीं मिलेगी ये सीखने को भी नहीं मिलेगी उनके क्या विचार होगा जिनके लिए सूत्र को इस रूप में रच रहे हैं तो इसको पढ़ने के लिए इसको जानने के लिए पाणिनि के जो रचन सूत्र का जो प्रणयन शैली है वो शैली जो है आपको भाषा काशिका वृत्ति के पठन पाठन से आपको ये समझने को मिलेगा तो ये जो है ये जिसका उपयोग जो है वो भाष्य के अध्ययन संदर्भ में भी मिलेगा जैसे आप भाष्यकार को पढ़ेंगे भाष्य महाभाष्य पढ़ेंगे तो वहां भी आपको सूत्रकार का जो रचन क्रम है उसके ऊपर ही सारे आक्षेप प्रत्याक्षेप है तो इसको ऐसे क्यों रचा उन्होंने इसको ऐसे क्यों नहीं रचा तो इसको आगे अनुवर्तयन्ति नानुवर्तयन्ति तदस्ति अनुवर्तिष्यामः सूत्र को एक योग विभागम कुर्मः ये सारी बात जो हम महाभाष में हम देखते हैं उसके लिए एक पाणिनि का एक अध्ययन क्रम यानी पाणिनि के जो सूत्रों का एक अध्ययन क्रम होना चाहिए तो एक पाणिनि को पाणिनि के जैसे पढ़ना चाहिए तब जो है भाष्यकार के जो सारे वचन है वो सारे स्पष्ट हो जाते हैं तो उसको पढ़ने के लिए ये जो काशिका वृत्ति का जो अध्ययन है वो बहुत लाभदायक है तो एक स्थान तो वो है दूसरा इसका एक और महत्व क्या है इसके गणपाठों का यथास्थान उल्लेख दूसरे शास्त्र दूसरे वृत्ति ग्रंथों में आप देखेंगे तो ये इसके जो गणपाठों का जो पठन पाठन है वो अलग है गणपाठ करके वो उसको अलग ही रख दिया है जैसे कंडवादिभ्यो यक एक सूत्र है कंडवादिभ्यो यक सूत्र में कंडवादि शब्द कंडु इत्यादि शब्द इनसे यक प्रत्यय होता है तो ये कह देते हैं तो कंडु इत्यादि शब्द इत्यादि शब्द कुत्र कंडवा गणपाठ में आपको देखना पड़ेगा कि गणपाठ जाएंगे तो वहां कंडु कंडवादि गण को ढूंढना है तो उसके बाद उसको अन्वेषण करके अच्छा इन सारे शब्दों से यक प्रत्यय होगा तो ये जो ग्रंथांतर प्रक्रमण जो है उसकी आवश्यकता नहीं पड़ेगी क्योंकि आपको काशिका वृत्ति में उसी स्थानों में उसी सूत्रों के उसी स्थानों में आपको वो सारे गणों का उल्लेख वहीं मिलेगा इसी का अनुकरण जो है बाद के सारे ग्रंथकारों ने जिन्होंने भी वृत्तियों को वहां पर उन्होंने अपने अपनी शैली से वृत्तियों को लिखा है तो उन सारे ग्रंथकारों ने इसी काशिका के जो शैली है उसको अपनाया उन्होंने तो इसके बाद के सारे वृत्ति ग्रंथों में आपको गणपाठ तत्र ही उसी स्थानों में आपको देखने को मिल सकता है परंतु उसके जो प्रारंभिक कर्ता जो है वो काशिकाकार है तो यथास्थान में उसका गणपाठों का जो समावेश है वो पहले जो है वो अगर आपको सबसे पाठांतर आपको देखना हो जैसे इस कुछ वृत्तियों में एक शब्दों का त्याग है कुछ शब्दों का जोड़न है तो इसका मूल आपको अगर पढ़ना हो देखना हो तो आपको वृत्ति का जो आधार ग्रंथ होगा तो वो काशिका वृत्ति ग्रंथ ही होगा तो ये एक विशेष है और दूसरा और तीसरा विशेष क्या है इस काशिका वृत्ति के पठन पाठन से आपको पूर्वाचार्यों की जो अभिप्राय है मतभेद है वो सारे जो है आपको ज्ञात होंगे तो ये सारी बात जो है उसमें विशेष है और इसके जो उदाहरण प्रत्युदाहरण जो हम वृत्तियों में देखते हैं इस काशिका वृत्ति में के उदाहरण और प्रत्युदाहरण उसके देखेंगे तो उसमें बहुत एक जो ज्यादातर अंश जो है वो प्राचीन आचार्यों के जो प्रसिद्ध उदाहरण हुआ करते थे उन्हीं उदाहरणों को यहाँ पर उल्लेखित किया है जैसे आप कौमुदी के आज ग्रंथ पढ़ेंगे तो उसमें क्या है रामा रामो रामा इस शब्द के
निष्पत्ति के अनुरूप व्याख्यान जो है वहां पर देखने को मिलता है। तो उन सारे सूत्रों के उदाहरण क्या होंगे, रामा रामो रामा इत्यादि शब्द ही होंगे। परंतु यहाँ आप काशिका वृत्ति में आप देखेंगे तो यहाँ जो है प्राचीन आचार्यों के जो प्रसिद्ध उदाहरण है उन्हीं को यहाँ पर प्रदर्शित किया है। तो इससे क्या एक और लाभ क्या मिलता है कि प्राचीन काल प्राचीन वृत्तिकारों के जो काल है उसका एक परिचय हो जाता है, उसके साथ साथ उनके इतिहास के जितने शब्दों के व्यवहार जो होता था उसका परिचय हो जाता है, उसके साथ उस काल की जो संस्कृति थी उसकी भी परिचय हो जाती। तो ये सारी बात जो है काशिकावृत्ति के अध्ययन से आपको ये सारी बात जो है वो देखने को मिलती है। तो ये सारी बात जो है एतत् सर्वम अस्य काशिकावृत्ते अध्ययनस्य फलम्। काशिकावृत्ति ही किमर्थम इति चेत् एतत् सर्वम् अस्ति उपयोगः अस्य काशिकाग्रन्थस्य काशिकावृत्तेः ग्रन्थस्य पाठनं किमर्थम् अथवा पाठनं किमर्थम् इति चेत् अस्य एतानि सर्वाणि प्रयोजनानि सन्ति, अतः अध्येयम्। प्रश्नाः सन्ति वा, प्रष्टव्यं किमपि अस्ति वा? अत्र विरमामि अहं, कुतः इति चेत् अग्रे ग्रन्थस्य प्रवेशः भवति, अत्र विरमामि। प्रष्टव्यं किमपि अस्ति चेत् पृच्छन्तु, कृपया निस्सन्देहं पृच्छन्तु यदिष्यते। यतोहि ग्रन्थः किमर्थः इति जानीमः चेदेव अग्रे तस्य पठने उत्साहः भवति। काशिकायाः बहु महत्त्वमस्ति वस्तुतः इदानीम् अवगम्यते, इत्युक्ते सूत्रस्य साक्षात् अर्थः ज्ञातव्यः चेत् काशिका एव द्रष्टव्या इति कदाचित् भाति। कौमुदीं पश्यामः चेत् कदाचित् अन्यत् किमपि भवति, तत्तु तस्य सन्निवेशः भिन्नः, किन्तु साक्षात् अर्थः तु काशिकायामेव। एक बात मैं यहाँ पर बताना चाहूंगा कि यहाँ जो न्यूनतम विषय है, जो विषय यहाँ पर छूट, आपको कुछ न्यूनता है, इसमें कुछ कमी है, ये आप दिखता है तो उसको आप दूसरे ग्रंथों में आप जा सकते हैं। उन ग्रंथों में जो कमी है तत्र अंशाः ये न्यूनाः सन्ति, तेषाम् अन्वेषणं चेत् करणीयं तर्हि काशिका। एतद् उभयं परस्परम् आपूरयन्ति, अद्य विद्यमानासु ग्रन्थेषु अत्र अनुपलभ्यमानाः विषयाः भविष्यन्ति, अत्र विद्यमानाः तत्र अनुपलभ्यन्ते। एतत् सर्वम् एतद् उभयं तत्र एक क्रम हम जब अध्ययन करके आए थे, उत्तर भारत से अध्ययन करके दक्षिण भारत यहाँ पाठशाला में पढ़ने आए थे, तो हमें ये जरूर लगा कि जो अष्टाध्यायी का जो आज का जो क्रम है जो पढ़ते हैं हम लोग, या सिर्फ काशिकावृत्ति के जो प्राचीन क्रम है उसी को पढ़ने वाले हैं वो भी अपूर्ण है, या सिर्फ केवल ही कौमुदी पढ़ते हैं तो वो भी कुछ अपूर्ण से ही लगते हैं। अगर आपको संपूर्ण ज्ञान व्याकरण शास्त्र का एक एक संपूर्ण एक पिक्चर अगर आपको चित्र एक मस्तिष्क में अगर चाहिए तो आपको दोनों प्रकारों का जो दोनों प्रणाली है उन दोनों का अध्ययन करना है। एक सिर्फ काशिका का पढ़ने से पूर्णता नहीं आती है, केवल कौमुदी के पढ़ने से भी पूर्णता नहीं आती, उन दोनों के पठन पाठन से ही एक पूर्णता। एक बार काशिका को पढ़ें उस क्रम से पढ़ें, दूसरी बार फिर कौमुदी क्रम को पढ़ें, फिर हो सके तो फिर एक बार काशिका की आवृत्ति करें। तो एक ऐसे एक अध्ययन आप करेंगे तो व्याकरण शास्त्र का एक पूरा समग्र एक चित्र आएगा मस्तिष्क में, सूत्रकार के क्या आशय है। तो ये सारी बात जो है आपको काशिका के पढ़ने से ही आपको अगर कौमुदी को ठीक से समझना हो तो आपको काशिका पढ़नी है, आपको काशिका ठीक से समझनी हो तो आपको व्याकरण को ठीक से समझना, आपको कौमुदी का भी अध्ययन करना जरूरी है। तो ये दोनों बात जो है दोनों पूरक हैं। तो इसको ये नहीं समझना चाहिए कि ये तो बहुत प्राचीन ग्रंथ है तो इसके सारे सार जो है उसमें, यद्यपि वहां पर है ही, आपको कौमुदी में सारे ही बात मिल जाएंगे ऐसा है तो ऐसा नहीं है। कौमुदी में सारे विषय जो है उल्लेखित नहीं है, बहुत से विचार जो है उसमें उल्लेखित नहीं है जो यहाँ काशिका के पठन मात्र से आपको इसकी सारी जानकारी मिल सकती है। नमस्ते महोदय। हाँ, वामनस्य जयदेवस्य वृत्तिग्रन्थानां मेलनं काशीनगरे अभवत्। वामनः
कस्य प्रदेशस्य आसीत्? तस्य कुत्रापि उल्लेखः नास्ति, उभौपि जयादित्यः कुत्रस्थः, वामनः कुत्रस्थः, तस्य कः देशः इत्यस्य उल्लेखः कुत्रापि नोपलभ्यते। तदनन्तरमपि एतेषां कुत्र अस्य जन्म कुत्र आसीत्, एषाम् एतेषाम् आवासः कुत्र आसीत् इत्यस्य विषयेपि किमपि उल्लेखः नास्ति। एतद् उभयोरपि सम्मिश्रणं जातं खलु वामनरचितस्य ग्रन्थस्य, जयादित्यरचितस्य च ग्रन्थस्य सम्मिश्रणं यद् जातं तद् काशीनगरी मध्ये जातम् इति अस्ति, तदपि कदा जातम् इति विषये कुत्रापि उल्लेखः नास्ति। धन्यवादः। तत् सम्मिश्रणं कदा जातम् इत्यस्य विषये अपि तत्र कश्चन सन्देहः, परन्तु एतत् वर्तते भाषावृत्तिग्रन्थम् अथवा भागवृत्तिग्रन्थं पश्यामः तस्य कालः निर्णीतः अस्ति, तत्र खण्डनं वर्तते इति कारणेन, तद् लभ्यते इति कारणेन अस्य ऊहः क्रियते यत् भागवृत्तेः पूर्वमेव सम्मिश्रणं जातम् इति। तत् सम्मिश्रणविषयेपि उल्लेखः नास्ति कालस्य, एतेषां स्थानस्य विषये अपि कश्चन उल्लेखः नास्ति, कः तस्य प्रदेशः कः आसीत्, जयादित्यस्य वा वामनस्य वा कः प्रदेशः इति तत्र उल्लेखः नास्ति इतिहासे, दुर्लभः। अस्तु, अन्यत् प्रष्टव्यमस्ति वा किमपि? प्रष्टव्यं किमपि न स्यात्, किन्तु एकं स्वानुभवं वदामि, यदा मम काशिकायाः महत्त्वं कदा ज्ञातम् इति, तत्र कौमुद्यां संयोगान्तस्य लोपः इत्यस्ति, एवं विप्रतिषेधे परं कार्यं, बहु मुख्यं सूत्रद्वयं, बहूनि वर्षाणि तस्य साक्षात् उदाहरणं किम् इत्येव न ज्ञातं, यतोहि तत्र केवलं सः प्राप्तिं प्रतिपद्य निराकरणमेव करोति, तस्य किम् उदाहरणम् इति अन्विष्य तादृशानां बहूनां सूत्राणाम् उदाहरणानि न सन्ति तत्र कौमुदी मध्ये, बहूनां तादृशानां सूत्राणाम् उदाहरणानि न सन्ति। आम्, कुत्र न भवति इति ज्ञायते, कुत्र भवति इति तु न ज्ञायते साक्षात् तत्र, तदनन्तरम् एव मया यदा काशिकाधीता तत्र साक्षात् उदाहरणं दीयते, तदा एव एतैः महाबलेश्वरभट्टाः अपि एकदा एतद् निरूपितवन्तः, क्वचित् सभायां वा पाठशालायां वा आगत्य वा कुत्रापि ज्ञायते, कुत्रापि न ज्ञायते, परन्तु तैः उक्तमासीत् सूत्रस्य सम्पूर्णं ज्ञानं परिचयः चेत् अपेक्षितश्चेत् तर्हि एकवारं काशिकां पठित्वा कौमुदीं परिशीलयन्तु इति। सत्यं, प्राचीनान् पठतु, तदनन्तरं ये इदानीं अर्वाचीनाः ये विद्वज्जनाः सन्ति तेषां विमर्शः एतत् सर्वं ज्ञातुं शक्यते, परन्तु आदौ तावत् प्राचीनानाम् अध्ययनं भवेत् इति तेषाम् अभिप्रायः आसीत्। प्राचीनान् अनधीत्य यदि अर्वाचीनानां मतं यदि एवं वा एवं वा स्फोटस्य अयं विचारः, तस्य अयं विचारः, कर्मत्वम् एवं कर्तृत्वम् एवम् इति सर्वं यदस्ति तस्य प्राचीनानामपि कोऽभिप्रायः इति सर्वं परिशील्य पठन्तु इति तैरुक्तमासीत् एकवारं, कौमुदी अध्ययनसन्दर्भे अपि काशिकायाः अध्ययनम् अपेक्षितम् इति तैरुक्तम्। अस्माकं गुरुचरणानामपि अयमेव आशयः आसीत्, अतः यदा वयं उत्तरदेशात् आगताः ते अत्यन्तं सन्तुष्टाः, तर्हि इदानीं चर्चायां मध्ये यदा अस्य सूत्रस्य अध्यापनं भवति स्म एकस्य सूत्रस्य, तदा ते पृच्छन्ति काशिकायां किम् उक्तमस्ति, काशिकाम् एकवारं तस्य श्रवणं कृत्वा वस्तुतः इदानीं शृङ्गेरीमठतः तत् प्रकाशनमपि कृतम् अस्ति, पञ्चसन्ध्यन्तस्य भागस्य काशिका कौमुदी सहितम् उभयं मिलित्वा पठनीयम् इति। तस्य कः क्रमः तर्हि? कौमुदीक्रमः, यतोहि कौमुद्यां क्रमभङ्गे सति न ज्ञायते एव, लिङ्क् नश्यति न तत्र कुत्रापि, कौमुदीक्रमेण पञ्चसन्ध्यन्तं, किन्तु प्रतिसूत्रं काशिका अपि अस्ति तत्र, बहु सम्यक् कृतमस्ति। सत्यं सत्यं,
अत्र अनुवृत्तिः इत्यादिकं सर्वं सुकरं भवति काशिकाध्ययने. अनुवृत्ति ज्ञानं तावत् प्रकरणस्य ज्ञानं तावत् सूत्रकारस्य कुत्रस्थं सूत्रं इदानीं यथा अत्र पश्यामः पूर्वत्र सिद्धमिति संज्ञाप्रकरणे एव अस्ति. इति सूत्रस्य व्याख्यानं संज्ञाप्रकरणे एव कृतमस्ति. तत् एतच्च सूत्रकारेण ज्ञापितम् एतत् सर्वं तत्र अत्र अ इति सूत्रस्य संज्ञाप्रकरणे आदौ एव पठामश्चेत् यदि अद्यत्वे तावत् अष्टाध्यायी संस्मरणमपि न कश्चित् करोति तत्र अस्य सूत्रस्य किं स्थानं, कुत्र अस्ति इदं सूत्रं, संज्ञाप्रकरणे अस्ति इति कस्मिन् कै मया कश्चन पृष्टः छात्रः इति सूत्रं कुत्र अस्ति भोः, संज्ञाप्रकरणे अस्ति इत्युक्तं. संज्ञाप्रकरणं स्थानं, संज्ञाप्रकरणं व्याख्याने स्थानं, परन्तु सूत्रे सूत्रपाठे कुत्र, अन्ते अस्ति, सर्वस्य अन्ते अस्ति, एतत् सर्वं तावत् न ज्ञायते. अद्यत्वे येन क्रमेण पठ्यते तेन क्रमेण सूत्रकारस्य आशयः न ज्ञायते इति मन्ये. शब्दनिष्पत्तिस्तु भवति, सूत्रकारस्य कः अभिप्रायः आसीत्, सूत्रकारः शब्दान् कथं पश्यति सः, यदि पाणिनिः चेत् अवगन्तव्यः तर्हि सूत्रक्रमेण एव अवगन्तव्यः खलु. तद् मम अभिप्रायः तथा. यथा भवता सम्यक् उक्तं, परस्परं तत् काम्प्लिमेण्टरि एव, उभयं काम्प्लिमेण्टरि पश्यामः चेदेव सम्पूर्णं चित्रं ज्ञायते कथं किं किम् अस्ति, कीदृशं चिन्तनम्. उभयं करणीयं, छात्रैः उभयमपि करणीयं, परन्तु कालः अपेक्षितः, महान् कालः अपेक्षितः, महान् उत्साहः अपेक्षितः, डेडिकेशन् इत्यादिकं सर्वम् अपेक्षितम्. आजीवनं व्याकरणाध्ययनम्, अतः जयन्तेन उक्तं व्याकरणं मरणान्तं व्याधिः. एकवारं यदि प्रविशति तर्हि तस्मिन्नेव आजीवनं समाप्यते. व्याकरणस्य अध्ययने एव शास्त्रं विपुलमस्ति, अतः शब्दाः विपुलाः इति कृत्वा शास्त्रमपि अस्य, अतः एव महाभाष्यम् इत्यस्य महत् शब्दस्य प्रयोगः कृतः. भाष्यम् इति वक्तुमपि शक्यते, परन्तु महत्त्वं तु किं, गाम्भीर्यमपि बहु अस्ति, तत्र विषयाः अपि बहवः सन्ति, परन्तु तथैव तस्य प्रमाणमपि बहु विस्तारस्ति भवतु. अस्तु, तर्हि अग्रिमसप्ताहतः सप्ताहे एकं पाठं कुर्मः, प्रतिसप्ताहे एकं पाठं कुर्मः, प्रतिसप्ताहं तावत् एकं पाठं कुर्मः, अथवा बुधवासरे अथवा गुरुवासरे, बुधवासरे एव कुर्मः. यदि एकस्मिन् बुधवासरे यदि न शक्यते तर्हि तस्य अनन्तरदिने गुरुवासरे कर्तुं. तर्हि अग्रिमबुधवासरे त्रिवादने, अग्रिमबुधवासरे त्रिवादने एव कुर्मः. अस्तु, शास्त्रं प्रविशामः. भवतु सर्वेभ्यः राम राम राम. प्रष्टव्यं यत्किमपि अस्ति तर्हि तत् ग्रूप् मध्ये सूचयन्तु, अनन्तरं यदि प्रश्नः चेत् आगच्छन्तु तर्हि तत्र ग्रूप् मध्ये सूचयन्तु यथामति. अस्तु अस्तु अस्तु, राम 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 सर्वेभ्यः.